अभिमतं भूरि मे भूतिहेतुः मूर्धन्येषोऽञ्जलिर्मे दृढतरमिह ते बध्यते बन्धभाष क्षेत्रे दात्रे सुखानां भजति भुवि भविष्यद्विधात्रे द्युभद्रे अत्यन्तं सन्ततं त्वं प्रदिशपदयुगे हन्त सन्तापभाजाम् अस्माकं भक्तिमेकां भगवतौ तते माधवस्याथ वायुः सा भ्रोष्णाभीषु शुभ्रप्रभमभय नभो भूरिभूभृद्विभूति भ्राजिष्णुर्भूरुभूणां भवनमपि विभो भेदि बभ्रे बभुवे येन भ्रूविभ्रमस्ते भ्रमयतु सुभृशं बभ्रुवद्भुर्भृताशां भ्रान्तिर्भेदावभास स्थितिभयमभिभूर्भोक्ष्यतो मायि भिक्षून् एवं भावं भजन्ते सुरमुखसुजनाराधितन्ते तृतीयं भासन्ते भासुरैस्ते सहचरचलितैश्चोमरैश्चोरुवेशोः वैकुण्ठे कण्ठलग्नस्थिरशुचिविलसत्कान्तितारुण्यलीला लावण्या पूर्णकान्ता कुचभरसुलभाश्लेषसम्मोदसान्द्रोः आनन्दान्मन्दमन्दादरति मरुतः कुन्दमन्दारनन्द्यावत्तामोदान् दधाना मृदुपदमुदितोद्गीतकैः सुन्दरीणां वृन्दैरावन्द्यमुक्तिं दहिमघुमदनाहीन्द्रदेवेन्द्रसेव्यै मुकुन्दे मन्दिरेऽस्मिन् अविरतमुदयन्मोदिनां देवदेवा उत्तप्तात्युत्कटत्वट्प्रकटकटकटध्वानसङ्घट्टनोद्य विद्युद्व्यूढस्फुलिङ्गप्रकरविकिरणोत्क्वाथिते बाधिताङ्गान् उद्गाढं पात्यमाना तमसि तदयितः किङ्करैः पङ्किलेते पन्तिर्ग्राम्णां गरिम्नाग्लपयति हि भवद्वेषिणो विद्वदाद्या अस्मिन्नस्मद्गुरूणां हरिचरणचिरध्यानसन्मङ्गलानां युष्माकं पार्श्वभूमिं द्रुतरणरणिकस्वर्गिसेव्यां प्रपन्नः यस्तूदास्ते स आस्ते अधिभवमसुलभक्लेशनिर्मोकमस्तप्रायानन्दं कथञ्चित् न वसति सततं पञ्चकष्टेति कष्टे क्षुक्षामान् रोक्षरक्षोरधकरनखरक्षुण्णविक्षोभिताक्षान् आमग्नानन्दकूपे क्षुरमुखमुकरैः भक्तिभिर्वीक्षताङ्गान् पूयाशृण्मोत्रविष्टा कृमिकुलकलिले तत्क्षणक्षिप्तशक्त्याद्यस्त्रव्राताद्य